ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ವಟಸಾವಿತ್ರಿ ವ್ರತವನ್ನು ಜ್ಯೇಷ್ಠ ಅಮಾವಾಸ್ಯೆ ಎಂದು ಆಚರಿಸಲಾಗುತ್ತದೆ ಈ ದಿನ ಸುಮಂಗಲಿಯರು ಈ ಮಂತ್ರವನ್ನು ವಟವೃಕ್ಷ ಅಂದರೆ ಆಲದ ಮರದ ಬಳಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದರೆ ತುಂಬ ಉತ್ತಮ ನಿಮ್ಮ ಮನೆಯ ಹತ್ರ ಆಲದ ಮರ ಇಲ್ಲದಿದ್ದರೆ ಅಥವಾ ಬೇರೆ ಯಾವುದಾದರೂ ಕಾರಣದಿಂದ ಆಲದ ಮರ ಇರುವ ಕಡೆ ಹೋಗಲಿಕ್ಕಾಗದಿದ್ದರೆ ಮೊಬೈಲಲ್ಲಿ ಆಲದ ಮರದ ಫೋಟೋವನ್ನು ಓಪನ್ ಮಾಡಿ ಅದರ ಎದುರುಗಡೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿ ಅಥವಾ ಆಲದ ವೃಕ್ಷವನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಈ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಈ ವಿಡಿಯೋದಲ್ಲೂ ಆಲದ ಮರದ ಚಿತ್ರವಿದೆ ಹಾಗಾಗಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಆಲದ ಮರದ ಚಿತ್ರವನ್ನು ನೋಡಿ ಹಾಗೂ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಅಥವಾ ಜಪಿಸಿ ಮಂತ್ರದ ಫಲ ಹೇಳುವ ಮೊದಲು ಈ ವ್ರತಾಚರಣೆಗೆ ವಟವೃಕ್ಷ ಅಂದರೆ ಆಲದ ಮರವೇ ಯಾಕೆ ಮುಖ್ಯ ಅಂತ ತಿಳ್ಕೊಳ್ವಾ ಆಲದ ಮರದ ಮೂಲದಲ್ಲಿ ಅಂದರೆ ಬೇರಿನಲ್ಲಿ ಶ್ರೀ ದೇವರು ವಾಸಿಸುತ್ತಾರೆ ಮತ್ತು ಎಲೆಯಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ವಾಸಿಸುತ್ತಾರೆ ಕೆಲವರ ಪ್ರಕಾರ ಆಲದ ಮರದಲ್ಲಿ ಬ್ರಹ್ಮ ವಿಷ್ಣು ಹಾಗೂ ಶಿವದೇವರ ವಾಸವಿದೆ ಮತ್ತು ಶಾಸ್ತ್ರಗಳ ಪ್ರಕಾರ ಶ್ರೀ ದೇವರು ಮುನಿಗಳ ಎದುರಿಗೆ ಆಲದ ಮರವಾಗಿ ಪ್ರತ್ಯಕ್ಷರಾದರು ಹಾಗಾಗಿ ಈ ದಿನ ವಟವೃಕ್ಷ ತುಂಬ ಮುಖ್ಯ ಈಗ ಈ ಮಂತ್ರದ ಫಲವನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ ಈ ಮಂತ್ರ ಅಖಂಡ ಸೌಭಾಗ್ಯತ್ವವನ್ನು ಕೊಡುತ್ತದೆ ಸಂತಾನ ಭಾಗ್ಯ ಕೊಡುತ್ತದೆ ಹಾಗೂ ಸುಖವನ್ನು ಕೊಡುತ್ತದೆ ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ ಸಾವಿತ್ರಿ ದೇವಿಯ ಪತಿಯ ಹೆಸರೇನು ಎ ಗುಣವಾನ್ ಬಿ ಸತ್ಯವಾನ್ ಸಿ ಧನವಾನ್ ಡಿ ವಿದ್ಯಾವಾನ್ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಡಿನ ವೀಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ವಟಸಾವಿತ್ರಿ ವಿಶೇಷ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ವಿಷ್ಣುದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಅವೈದವ್ಯಂ ಚ ಸೌಭಾಗ್ಯಂ ದೇಹಿತ್ವಂ ಮಮ ಸುವ್ರತೆ ಪುತ್ರಾನ್ ಪೌತ್ರಾಂಶ ಸೌಖ್ಯಂ ಚ ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्ं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्ं नमोस्तु अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोऽस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्ं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम ouais सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्ं नमोस्तुते अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तुते, ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्ं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोऽस्तुते अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तुते अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते अवैधव्यं च अवै सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैदव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तु अवैदव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुवृते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणार्घ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तुते अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तुते अवैदव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाद्यं नमोस्तु ते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोऽस्तुते अवैधव्यं च सौभाग्यं देहित्वं मम सुव्रते पुत्रान् पौत्रांश्च सौख्यं च ग्रहाणाघ्यं नमोस्तु ते धन्यवादलु